ఓం శ్రీ పరమాత్మనే నమః. అత చతుర్థోధ్యాయః జ్ఞానకర్మ సన్యాసయోగః. శ్రీ భగవానువాచ ఇమౌ విభస్తతే యోగం ప్రోక్తావానహమవ్యయం వివస్వాన్మనవే ప్రాహ మనురిక్ష్వాకవే బ్రవీత్. ఏవం పరంపరా ప్రాప్తం ఇమం రాజర్షయో విదుః సకాలేన మహతాం యోగో నష్ట పరంతపం. స ఏవాయం మయా తేద్య యోగ ప్రోక్తా పురాణదః. భక్తోసి మే సగా దేహి రహస్యం హేతు ఉత్తమం. అర్జునోవాచ అపరం భవతో జన్మ పరం జన్మ వివస్వతః కథమేతత్ విజానీయాన్ త్వామాదౌ ప్రోక్తవానితి. శ్రీ భగవానువాచ బహూని మే వ్యతీతాని జన్మాని తవ సార్జున తత్యావౌ వేద సర్వాణి నత్వౌ వేత్త పరంతప. అజోపి సన్నవ్యయాత్మా భూతానాం శ్రేవాపి సన్ ప్రకృతిం స్వామధిష్ఠాయ సంభవామ్యాత్మ మమాయయా. యథా యథా హి ధర్మస్య గ్లానిర్భవతి భారత అభ్యుత్థానమధర్మస్య తదాత్మానం సృజామ్యహం పరిత్రాణాయ సాధూనాం వినాశాయ చ దుష్కృతాం ధర్మ సంస్థాపనార్థాయ సంభవామి యుగే యుగే. జన్మ కర్మ సమే దివ్యం ఏవయ్యో వేతి తత్వతః త్యక్త్వా దేహం పునర్జన్మ నైతి మామేతి సోర్జున. వీతారాగభయక్రోధాః మన్మయా మాముపశ్రితాః భగవో జ్ఞానతపసా భూతా మద్భావమాగతాః. ఏ యథా మాం ప్రపద్యంతే తాం సతైవ భజామ్యహం మమ వర్త్మానువర్తంతే మనుష్య పార్థ సర్వశః. కాంక్షత్ కర్మాణం సిద్ధిం యజంత ఇహ దేవతాః. క్షీబ్రం హి మానుషే లోకే సిద్ధిర్భవతి కర్మ చ. చతుర్వర్ణ్యం మయా సృష్టం గుణకర్మ విభావశః. తస్య కర్తారమభిమాం విద్య కర్తారమవ్యయం. నమం కర్మాణి లింబంతి నమే కర్మ బలే స్పృహ. ఇది మాయయ్యోపి జనాని కర్మ భిన్న సబధ్యతే. ఏవం జ్ఞాత్మా కృతం కర్మ పూర్వైరపి ముముక్షుభిః గురుకర్మైవ తస్మాత్త్వం పూర్వతరం కృతం. కిం కర్మ కిమకర్మేతి కవయోప్యత్ర మోహితాః. తత్తతే కర్మ ప్రవిక్ష్యామి యజ్ఞాత్వా మోక్షసే శుభాత్. కర్మేణ హ్యపి భూతవ్యం చ వికర్మణః అకర్మణశ్చ భూతవ్యం గగనా కర్మణో గతిః. కర్మణ్యకర్మ యః పశ్యేత్ అకర్మణి చ కర్మ యః స బుద్ధిమాన్ మనుష్యేషు సయుక్త కృష్ణ కర్మ కృతే. యస్య సర్వే సమారంభాః కామ సంకల్పవర్జితాః జ్ఞానాగ్నిదగ్ధ కర్మాణం తమాహు పండితం బుధా. త్యక్త్వా కర్మ బలాసంగం నిత్యతృప్తో నిరాశ్రయః కర్మణ్యపి ప్రవృత్తోపి నైవ కించిత్ కరోతి సహ
निराशीर्यच्चित्तात्मा त्यक्त सर्वपरिग्रहः शरीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषम् यत्रुश्चालामसन्तुष्टः तन्वादीतो विमत्सरः समसिद्धावसिद्धौश्च कृत्वापि न निबध्यते गतसङ्गस्य मुक्तस्य ज्ञानावस्थितचेतसः यज्ञायासरतः कर्म समग्रं प्रबलीयते ब्रह्मार्पणं परब्रह्म हविः ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्माग्वैवेतेन गन्धव्यं ब्रह्मा कर्म समाधिना दैवमेवापरे यज्ञं योगिनः पर्युपासते ब्रह्माज्ञावपरे यज्ञं यज्ञो नैवोपजुह्वति श्रोतार्थी नित्य इंद्रियाण्यन्ये संयमाग्निषु जुह्वति शब्दान्तिन् विषयान्यन्ये इंद्रियाग्निषु जुह्वति सर्वाणीन्द्रिय कर्माणि प्राणकर्माणि चापरे आत्मसंयमयो काग्नौ जुह्वति ज्ञानदीपिते द्रव्यायज्ञास्तपो यज्ञः योगयज्ञास्तथा परे स्वाध्यायज्ञानयज्ञश्च यतः संशितरौ वृता यज्ञशिष्टामृतभुजः यान्ति ब्रह्मसनातनं नायल्लोकेऽस्य यज्ञस्य कुतो यः पुरुषोत्तमम् एवं बहुविधा यज्ञाः वितता ब्राह्मणे मुखे कर्मजान् विद्धितान् सर्वान् नेतज्ञ देवज्ञात्वा विमोक्ष्यसे श्रेयान् द्रव्यमयात् यज्ञात् यज्ञात् ज्ञानयज्ञाः परन्तप सर्वं कर्माखिलं पार्थ ज्ञानेन परिसमाप्यते तद्विद्धि प्रणिपातेन परिभ्रष्टेन सेवया उपदेशयन्ति ते ज्ञानं ज्ञानिनस्तत्त्वदर्शिनः यज्ञात्वा न पुनर्मोगं ये वै यास्यसि पाण्डव येन भूतान्यशेषेण द्रक्ष्यस्यात्मन्यतो मयि अभिषेदसि पाप्येन सर्वाप्ये पापकृत्तमः सर्वज्ञानप्लवेनैव वृजिनं सन्दरिष्यसि यतैतांसि समिद्धोऽग्निः स्माताद् गुरुदोऽर्जुन ज्ञानाग्निः सर्वकर्माणि भस्मात् गुरुते तथा न हि ज्ञानेन सदृशं पवित्रमिह विद्यते ततस्वै योगसंसिद्धः कालेनात्मधिविन्दति श्रद्धावान् ज्ञानं तत्परः संयतेन्द्रियः ज्ञानं लब्ध्वा परां शान्तिं शृणोति गच्छति अज्ञाच्च श्रद्धनानश्च संशयात्मा विनश्यति नायल्लोकोऽस्ति न परः न सुखं संशयात्मनः योगसन्न्यास्तकर्माणं ज्ञानसञ्जिन्न संशयम् आत्मवन्दन्न कर्माणि निबध्नन्ति धनञ्जय तस्मात् अज्ञानसम्भूतं कृतज्ञानासिनात्मनः स्थितद्वैनं संशयं योगम् अधिष्ठोदिष्ट भारत। ओम तत्सत्।
इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानकर्मसन्न्यासयोगो नाम चतुर्थोऽध्यायः। ओम श्री परमात्मने नमः। अथ पंचमोऽध्यायः कर्मसन्न्यासयोगः। अर्जुन उवाच सन्न्यासं कर्मणं कृष्ण पुनर्योगान् च शंससि यश्रेययेतयोरेगं तन्मे ब्रूसि सनिश्चितम्। श्रीभगवानुवाच सन्न्यासकर्मयोगश्च निःश्रेयसकरावुभौ दयोस्तु कर्म सन्न्यासत् कर्मयोगो विशिष्यते। ज्ञाने स नित्यसन्न्यासी योनि द्वेष्टि न काङ्क्षति निर्द्वन्द्वो हि महाबाहो सुखं बन्धात् प्रमुच्यते। सांख्ययोगौ पृथक् बालाः प्रवदन्ति न पण्डिताः एकमप्स्याति तस्यम्य उभयोर्विन्दते बलम् यत्सङ्गात्यै प्रबध्यते स्थानां तत् योगैरपि गम्यते। एकं सांख्या च योगम् एकं सायां च योगं च यः पश्यति स पश्यति। सन्न्यासस्तु महाबाहो दुःखमाप्तुमयोगतः योगयुक्तो मुनिर्ब्रह्म न शिरोणति गच्छति। योगो युक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः सर्वभूतात्मा कुर्वन्नपि न लिप्यते। नैव किञ्चित् करोमीति युक्तो मन्येत तत्त्ववित्। पश्यन् कृष्णन् स्पृशन् जिघ्रन् अन्तन् कश्चिन् स्वशन् शिवन् स्वशन् वशन् प्रलभन् विसृजन् कृष्णन् उन्मिषत् निमिषत् नभि इन्द्रियाणीन्द्रियादेषु वर्तन्त इति धारयत्। ब्रह्माण्यादाय कर्माणि सङ्गं त्यक्त्वा करोति यः लिप्यते न स पापेन पद्मपत्रमिवाम्बसा। कायेन मनसा बुद्ध्या केवलै इन्द्रियैरपि योगिनः कर्म कुर्वन्ति सङ्गं त्यक्त्वात्मनुत्तये। युक्तः कर्म बलं त्यक्त्वा शान्तिमाप्नोति नैष्ठिकीम्। अयुक्तः कर्म कामकारेण भले शक्तो निबध्यते। सर्वकर्माणि मनसा सन्न्यस्यास्ते सुगौ वशि नवद्वारे पुरे देहि नैव कुर्वन्न कारयन् न कृत्वा न कर्माणि लोकस्य स्मृति च प्रभुः न कर्म फलवै योगं स्वभावस्तु प्रवर्तते। नातस्ते कश्चित् पापं न चैव सुकृतं विभुः अज्ञानेनावृतौ ज्ञानं तेन मुह्यन्ति जन्तवः। ज्ञानेन तु ततौ ज्ञानं येषां नाशितमात्मनः तेषामादिव्यवज्ञानं प्रकाशायति तत्परम्। तद्बुद्धयस्तथात्मानाः तन्निष्ठा तत्परायणाः गच्छन्त्य पुनरावृत्तिं निर्धूतकल्मषाः। विद्या विनशयं पन्ने ब्राह्मणे कविहस्तिनि श्रुतिसैव शवाबाके पाके च पंडिताः समदर्शनः इगैव तर्जितः सर्वगा येषां संशये स्थितं मनः
निर्दोषां हि समं ब्रह्म तस्माद् ब्रह्मणि ते स्थिता न भृगृषत्ये प्रियं प्राप्य नोद्विजत् प्राप्य च प्रियं स्थिरबुद्धिर्रसम्मूढः ब्रह्मविद् ब्रह्मणि स्थितः अह बाह्यस्य स्पर्शेत् वसक्तात्मा विन्दत्यात्मनि यत्सुखं स ब्रह्मयोगयुक्तात्मा सुगमक्षयनुष्णुते ये हि संस्पर्शजा भोगाः दुःखयोगो न येवते आत्मन्यन्तवखा कौन्तेय न तेषु रमते बुत शक्नोतीहैव यः सोढुं प्राक्शरीरविमोक्षणात् कामक्रोधोद्भवद्वेगं स युक्तः सखी नरः योगानः सुगतोऽन्रामः तदान्द्रियज्योतिरेव यः स योगी ब्रह्मनिर्वाणं ब्रह्मभूतोऽति गच्छति लभन्ते ब्रह्मनिर्वाणं ऋषक्षीणकल्मषा चिन्नन्वयित्वा यतात्मानः सर्वभूतहिते रताः कामक्रोधो वियुक्तानां यतिनायतचेतसाम् अभितो ब्रह्मनिर्वाणं वर्तते विदितात्मनां स्पर्शान् कृत्वान् बहिर्बाह्यान् सक्ष्मान् सैवान्तरे भ्रुवो स्पर्शन् कृत्वा बहिर्बाह्यान् शचित्वैवन्तरे भ्रुवुः प्राणापानौ समौ कृत्वा नासप्यन्द्रियाचचारिणौ यतेन्द्रियमनोबुद्धिः मुनिर्मोक्षपरायणः विगदेत्स्यो भयो क्रोधः यसदा मुक्त एव सः भोगाद्रायै यज्ञतपसां सर्वलोक महेश्वरं सुहृतं सर्वभूतानां यज्ञात्वा मां शान्तिनां मृत्सत् ओम तत्सत् श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे कर्म संन्यास योगो नाम पंचमोऽध्यायः। ओम श्री परमात्मने नमः। अथ षष्ठोऽध्यायः आत्मसंयम्य योगः। श्री भगवानुवाच अनाश्रितः कर्म बलं कार्यं कर्म करोति यः स सन्न्यासी च योगी च स न निर्नशाग्रियः यं सन्न्यासमिति प्रागुः योगन्तौ विद्धि पाण्डव स युक्तसन्न्यास सत्सङ्कल्प योगी भवति कश्चन आरुरक्षोर्मुनेर्योगं कर्म कारणमुच्यते योगारूढस्य तस्यैव शमः कारणमुच्यते यथा हीन्द्रियोर्देषु न कर्मस्वनुसुष्यते सर्वसङ्कल्पसन्न्यासी योगारूढस्तदोच्यते उत्तरेतात्मनात्मानं उत्तरेतात्मनात्मानं नात्मानमवसादयेत् आत्मैव्याख्यात्मनो बन्धुः आत्मैव रिपुरात्मनः बन्धुरात्मात्मनस्तस्य येनात्मैवात्मना जितः अनात्मनस्तु शत्रुत्वे वर्तेतात्मैव शत्रुवत् जितात्मनः प्रशान्तस्य
परमात्मा समाहितः शीतोष्णसुखदुःखेषु तदा मानापमानयोः ज्ञानविज्ञानतृक्तात्मा कूटस्थो विजितेन्द्रियः युक्त इत्युच्यते योगी समालोष्टाक्षमाकाञ्चनः सुहृदन्मित्रार्युदासीम मध्यस्ते मध्यस्तेष्य बन्धुषु साधुष्वपि च पापेषु समबुद्धिर्विशिष्यते योगी युगी च सततम् आत्मानं रगसि स्थितः एकाग्नीयत चित्तात्मा निराशूरपरिग्रहः सुशेषौतेश प्रतिष्ठाभ्य स्थिरमात्मनः न चास्युत्सरितं नानीतं शैलाजिनकुशोत्तरम् तत्रैकाग्रं मनः कृत्वा यदचित्तेन्द्रियक्रियः उपविश्यासने युञ्जान् योगमात्मविशुद्धये समकङ्कायशरेग्रीवं तारायन्नचलं स्थिरः सम्प्रेक्ष्य नासिकाग्रं त्वं संक्षेप्य नासिकाग्रं स्वं दिशन् चानवलोकयन् प्रशान्तात्मा विगतभिः ब्रह्मचारी व्रते स्थितः मनः संयम्य युक्त आसीत मत्परः युञ्जन्नेवं सदात्मानं योगी नियतमानसः शान्तिं निर्वाणपरमां मत्संस्थामधिगच्छति नात्यस्तु योगोऽस्ति न चैकान्तमनाश्नतः न शातिष्वप्नशीलस्य जागृतो नैव सार्जुन युक्ताहाराविहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखः यथा वियतं चित्तम् आत्मन्येवावतिष्ठते निःस्पृहः सर्वकामेभ्यः युक्त इच्युत्यते तथा यथा दीपो निवातस्तः नेत्रे सोमपमां स्मृता योगिनो यतचित्तस्य युञ्जन्तो योगमात्मनः यत्रो परमते चित्तं नित्यै योगसेवया यत्र सैवात्मनात्मानं पश्यन्नात्मनि दुष्यति सुगमान्द्यन्द्रियायुक्तत् बुद्धिरागस्य मन्द्रियं वेत्ति यत्र न चैवायं स्थितः चलति तत्त्वतः या यल्लब्ध्वा चापरल्लाभं मन्यते नातिकङ्गत ततः यस्मिन् स्थिनो न दुःखेन गुरुणापि विचाल्यते तद्विद्या दुःखसंयोग वियोगैयोगसञ्जिनं स निश्चयेन योक्तव्यः योगो निर्विण्णचेतसा सङ्कल्पप्रभवान् कामान् त्यक्त्वा सर्वान् शेषतः मनैस्वेन त्रियग्रामं विनियम्य समन्दतः शनैरुपरमेत् बुद्धया धृतिगृहीतया आत्मसंयते यतो यतो निश्चरति मनः सञ्चलमस्थिरं ततस्ततो नियम्यैतत् आत्मन्येव वशन्नयेत् प्रशान्तमनसं येनं योगिनं सुगमुत्तमम् उपैति शान्तरजसं ब्रह्मभूतमकल्मषं युञ्जन्नेवं सदात्मानं
योगी विगतकल्मषः सुगेन ब्रह्म संस्पर्शम् अत्यन्तं सुगमनुष्णते सर्वभूतस्तमात्मानं सर्वभूतानि चात्मनि ईशते योगयुक्तात्मा सर्वत्र समदर्शनः यो मां पश्यति सर्वत्र सर्वं च मयि पश्यति तस्यागन्न प्रणश्यामि स च मे न प्रणश्यति सर्वभूतस्थितयो मां भजन्ति ये तत्त्वमास्थितः सर्वथा वर्तमानोऽपि स योगी मयि वर्तते आत्मौपं येन सर्वत्र समं पश्यति योऽर्जुन सुगौ वा यति वा दुःखं स योगी परमात्मनः अर्जुन उवाच यो यै योगसत्त्वाय प्रोक्ता साम्येन मधुसूदन एतस्यागन्न पश्यामि सञ्जलत्वात् सितं स्थिराम् सञ्जलं हि मनः कृष्ण भ्रमादिबलवदृढं तस्याहन्निग्रहं मन्ये वायोरीव सुदुष्करम् श्रीभगवानुवाच असंशयं महाबाहो महादुर्निग्रहं चलम् अभ्यासेन तु कौन्तेय वैराग्येन चकृत्यते असह्यात्मा मना योगः दुष्प्रभाव इति मे मतिः वश्यात्मना तु यतता शक्यो वाप्तुमुपायतः अर्जुन उवाच अयति श्रद्धयो भेताः योगाश्च सलितमानसः अप्राप्य योगसंसिद्धिं कान्तिं कृष्ण गच्छति कच्चिन्नो भयविभ्राष्टः चिन्ना प्रमवनश्यति अप्रदिष्टो महाबाहो विमूढो ब्राह्मणपति एतन्मे संशयं कृष्ण चेतुमर्हस्य शेषतः वनस्य संशयस्यास्य चेतनचु उपद्यते श्रीभगवानुवाच पार्थ नैवेह नामुत्र विनाशस्तस्य विद्यते न हि कल्याणकृत्स्तु दुर्गतिं धात गच्छति प्राप्य पुण्याकृताय लोकान् उषित्वा शाश्वतीत् समाम् शशीनां श्रीमताङ्केः योगभ्रष्टोऽभिजायते अथवा योगिनामेव कुलो भवति धीमताम् एतद्धि दुर्लभतरं लोके जन्म यतीदृशम् तत्रातं बुद्धिसंयोगं लभते बहुर्वतेहिकं यतेच्छ ततो भूयः संसिद्धौ गुरुनन्दन पूर्वाप्याने सतेनैव क्रियते क्षयवशोभिसः ज्ञानासुरभियोगस्य शब्दब्रह्मादिवर्तते प्रयत्नान्यतमानस्तु योगी संसिद्ध किल्बिषः अनेक जन्म संसिद्धः ततो याति परां गतिं तपस्विभ्योऽधिको योगी ज्ञानेनाप्योऽभिमतोऽधिकः
कर्मि पश्यान्ति गो योगी तस्माद् योगी भवार्जुन योगी नामापि सर्वेषां मत्कनेनात्तरात्मना श्रद्धावान् भजते यो मां समे युक्ततमो मतः। ओम तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्री कृष्णार्जुन संवादे आत्मसंयम योगो नाम षष्ठोऽध्यायः। सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं स्वा सर्वपापेभ्यः मोक्षयिष्यामि मा शुचः। कृष्णार्पणम्।